सिंधुत्याय जाता हीराऊरुणालोही साम्रधूम्राऊर्रावाची पुरुषे द्रशी तो अस्मिन् रूपमोदधात् को मय्यानं च नामोजा गातुं को अस्मिन् कच्चेतु कच्चरितराणि पुरुषे को अस्मिन् प्राणमो वयत् को पानं व्यानमु समानमस्मिन् को देवोऽधिशिराय श्रीशिराय पुरुषे को अस्मिन् यज्ञमो दधाति को देवोऽधिपुरुषे को अस्मिन् सत्यं को लुतं कुतो मृत्यु कुतो मृतम् को अस्मै वासपर्यो दधात् को अस्यायुर्कल्पयतो बलं को अस्मै प्रायच्छत् को अस्या कल्पयज्जवम् केनापो अन्वोतरुत केनाहोरकरो दृजे उषसं केनानवैन्दकेनो सायं भवं दोरे को अस्मिन् देतोऽन्यो दधात् तन्तुरातायतां कि मेधां को अस्मिन् नद्यौ हत्को बाणं को नृतो ददौ तेनेमां भूमिमौर्णोत् केन पर्यो भवद्दिवम् केनाभिमन्ना पर्वतान् केन कर्माणि पुरुषः केनोपर्जन्यमन्वेति केन सोमां विचक्षणं केनो यज्ञं च श्रद्धां च केनास्मिन् ब्रह्मणः तेन श्रोत्रियमाप्नोति केनेमं पौरमेशिरम् केनेममग्निं पुरुषः केनो संवत्सरं मोमे ब्रह्मश्रोत्रियमाप्नोति ब्रह्मेमं पौरमेशिरम् ब्रह्मेममग्निं पुरुषो ब्रह्मो संवत्सरं मोमे केनो देवाम् अनुक्षीयति केन दैवो जनीर्विषाः केनेदमन्यन्नक्षत्रं केन सच्छत्रमुच्यते ब्रह्मो देवाम् अनुक्षीयति ब्रह्मदैवो जनीर्विषाः ब्रह्मेदमन्यन्नक्षत्रं ब्रह्म सच्छत्रमुच्यते केनेयं भूमिर्विहिता केन द्यौरुतो राहिता केनेदमूर्ध्वं तिर्यक्षान्तरिक्षं व्यजोहितं ब्रह्मोणा भूमिर्विहिता ब्रह्मद्यौरुतो राहिता ब्रह्मेदमूर्ध्वं तिर्यक्षान्तरिक्षं व्यजोहितं मूर्धानो मत्स्य संशीर्व्याथर्वार्धो यञ्जयतो मस्तिष्कादूर्ध्वप्रहिरो यत्पवो मानोरीर्यता तद्वाथर्वणशिरो देवकोशसमुद्दिता तत्प्राणो अविरक्षति शिरो अन्नमतो मनाः ऊर्ध्वोऽनुसृष्टा स्त्रियं सृष्टा स्रवादिश पुरुषा बभूवा पुरण्यो ब्रह्मो नो वेदेस्या पुरुष उच्यते यो वैतां ब्रह्मो नो वेदामृतेनावृतां पुरम् तस्मै ब्रह्मो च ब्राह्माश्च चक्षुप्राणं प्रजान् दोदु न वैतं चक्षुर्जहाति न प्राणो जरसः पुरा पुरण्यो ब्रह्मो नो वेदेस्या पुरुष उच्यते अष्टाचकरा नवद्वारा देवानां पुरो योध्या तस्यां हिरण्यकोशस्वर्गो ज्योतिषावृतः तस्मिन् हिरण्यये कोशे त्रयोरेति प्रोतिष्ठिते तस्मिन् यत्क्षमात्मन्वत्तर वै ब्रह्मविदो विदो प्रभ्राजो मानां हरिं यशोदा सम्परिवृतां पुरां हिरण्ययीं ब्रह्माविशापो राजिताम् अयं मे वर्णो मणिसवत्नक्षयो नो वृषा तेनारो भस्वतं जतून् प्रमृणीरुरस्यता प्रैणाञ्जनीः प्रमृणारो वत्वमनिस्ते असुपुरैता पुरस्तात् अवावेन्तवर्णेनो देवाभ्याचारमसुराणां स्वश्वाः अयं मणिर्वर्णो विश्ववेशसहस्राखो हरितोरिण्ययाः न शते शतु न दोरान् पादयाति पूर्वस्तान् तप्नुहि त्वाभियन्ति आयन्ते कृत्यां वितोतां पौरुषे आदयं भयातो आयन्त्वा सर्वस्मात् पापात् वरुणो वारिषिते वरुणो वारयातायन् देवो वनस्पतिः यक्ष्मो यो अस्मिन्नाविष्टसमो देवाहो वीवरन्नो स्वर्णं सुता यदि वैयासि पापमृगसृतिं यतिदावादजुष्टाम् अपरिच्छवात् शकुने पापवादादयं मनिर्वोरणो वारिष्यते अरात्या स्वानिर्त्या विचारार्थो वयातो मृत्युरोजीयतो वराद् वोरणो वारिष्यते जन्मे माता यन्मे पिता भ्रातरो यच्चो मे स्वायदेन शक्रुमा वयम्
ततो नो वारयिष्यते यन्देवो वनस्पतिः वर्णेन प्रव्योषिता भ्रातृव्यामे सबन्धवा असूतं रजोऽप्यो गुस्तेयन् त्वधमन्तमाः अरिष्टो अमरेशौरायुष्मान् सर्वपूरुषाः तम्मायम्बो रणो मणिपरिपातु दिशो दिशाः अयं मे वर्णो रोषि राजा देवो वनस्पतिः समे जतुं निवाधतामिन्द्रो दस्यु निवासुरान इमं विवर्मि वर्णमायुष्मान् शतशार्धः समे राष्ट्रं च क्षत्रं च पशूनो जश्च मे दधतो यथा वातो वनस्पतीन् वृक्षान् वनक्षोजोषा एवा सवत्नान् मे वनन्ति पूर्वान् जातामुदापोरान् वर्णस्वाभिरक्षतु यथा वातश्चाग्निश्च वृक्षान् धातो वनस्पतीनो एवा सवत्नान् मे त्राहि पूर्वान् जातामुदापोरान् वर्णस्वाभिरक्षतु यथा वातेन प्रक्षीणा वृक्षा शेरेण्यर्पिताः एवा सपत्नां समपर्षिणीन्यर्पय पूर्वान् जाताम् उदापोरान् वर्णस्वाभिरक्षतु तां सम्प्रच्छन्ति वर्णपुराधिष्ठात् पुरायुषा येनं पशुषु दिवसान्त्ये जात्यो राष्ट्रदिवसवाः यथा सूर्यो अतिभाति यथा सिन्तेजायितम् एवा मे वर्णो मणिकीर्तिं भूतिं यच्छतु तेजोसा मा समुक्षतु यशोसा समो नक्तु मा यथा यशश्चन्द्रमस्यादित्येजो नृचक्षोषि एवा मे वर्णो मणिकीर्तिं भूतिं यच्छतु तेजोसा मा समुक्षतु यशोसा समो नक्तु मा यथा यश पृथिव्यां यथास्मिन् जातवेदसि एवा मे वर्णो मणिकीर्तिं भूतिं यच्छतु तेजोसा मा समुक्षतु यशोसा समो नक्तु मा यथा यश कन्यायां यथास्मिन् संवृते रथे एवा मे वर्णो मणिकीर्तिं भूतिं यच्छतु तेजोसा मा समुक्षतु यशोसा समो नक्तु मा यथा यश सोमपीठे मरुवर्गे यथा यशाः एवा मे वर्णो मणिकीर्तिं भूतिं यच्छतु तेजोसा मा समुक्षतु यशोसा समो नक्तु मा यथा यशोऽग्निहोत्रे षट्कारे यथा यशाः एवा मे वर्णो मणिकीर्तिं भूतिं यशोसा समो नक्तु मा यथा यशो यजोमाने यथास्मिन् यज्ञाहितम् एवा मे वर्णो मणिकीर्तिं भूतिं यच्छतु तेजोसा मा समुक्षतु यशोसा समो नक्तु मा यथा यश प्रजापोतौ यथास्मिन् पौर्णमेशिनि एवा मे वर्णो मणिकीर्तिं भूतिं यच्छतु तेजोसा मा समुक्षतु यशोसा समो नक्तु मा यथा देवेष्वमृतं यथा सत्यमाहीतम् एवा मे वर्णो मणिकीर्तिं भूतिं यच्छतु तेजोसा मा समुक्षतु यशोसा समो नक्तु मा इन्द्रस्य प्रथमो रथो देवानामपोरो रथो वरुणस्य तृतीय इतो अहीनामपमारथो त्राणुमारो दधार्षतो दर्भशोचिस्तरुणमकमश्वस्य वारः परुषस्य वाराः अर्धस्य बन्धूराम् अवशिवेत पदाजो हि पूर्वेण चापोरेण च उरोपुलोतमीव दार्वहीनामरसं वारुग्राम् अरङ्कुशो निमज्जोन्मज्य पुनरब्रवीतो उदपलुतमीव दार्वहीनामरसं वारुग्राम् पैद्वोहान्तिकसरणीरं पैद्वश्चित्रमुदासितं पैद्वोरोतर्यास्य संविवेदपुरदात्वाः पैद्वप्रेहि प्रथमो नु त्वावयमेवोऽसि अहीन्यस्य तात्पथोयेन स्मा वयमेमसि इदं पैद्वो जायते रमस्य परायोणम् इमान्यर्भूतपदाहिग्न्यो वाजिनीवतः संयो तन्न विवो रद्भ्यात् तन्न संयो मतो अस्मिन् क्षेत्रे द्वावही श्री च पुमां च दावो रथा अरसासो इहाहो यो ये अन्ति ये चोदूरके धनेन अन्विवृष्टिगमयं दण्डेनागोतम् अगाश्वस्येदम्बे जजं वयो स्वजस्योजा इन्द्रो मे हिमगायन्तवयं पैद्वोरन्धयतो पैद्वस्य मन्महे वयं शिरस्योऽशिरराम्नः इमे पश्चाप्रदाकमप्रदीद्योतासते नष्टासो नष्टबीजाहता इन्द्रेण वज्रिना जघानेन्द्रो जग्निमा वयं हतास्तिरशिराजयो निविष्टा सप्रदाकवा दर्विङ्करिकरतं द्वित्रं दर्वेषु तञ्जोयि
कैलाटिका कुमारिका सका खोनति वेशजम् हिरण्यैर्विरव्रीविरगिरीणां वदानुजु आयमो गर्मिवा विजकृष्ण्यापो राजितः स वै स्वजस्य जम्बो उभयोर्वृष्टिकस्य च नरो मे हिमरन्दयन् मित्रश्च वरुणश्च वातापर्यन्यो वा इन्द्रो मे हिमरन्दयन् प्रदाकुञ्चप्रदाक्वम् स्वजं तिरचिराजिं कसर्णीलं दशोनसिम् इन्द्रो जगान प्रथमं जो निदारो महेतवा तेषामुत्रीयमाणानां क्वः वित्तेषामसदृशा न संशीर्षाण्यगरो वम्बौन्दिशैव कर्वोरं सिन्धोर्मध्यं परेत्यभ्यो निजमहेर्विजम् अहीनां सर्वेषां विषं परावन्तु सिन्धो वा हता शिरश्चिराजयो निविष्टा सप्रदाकवा ओषधीनामहं वृणौर्वरीरिव साधुया नयाम्यरवतीरिवाहे निरयतु ते विषम् यदग्नौ सूर्ये विषं पृथिव्यामोषधि सूयतो काण्डाभिजं कनकनोकं निरयित्वैतु ते विषम् ये अग्निजा ओषधिजा अयीनां ये अप्सुजा विद्युत आवभूः येषां जातानि बहुधा महान्ति तेभ्यः सर्पेभ्यो नमो दाविदेम सौदीनामासि कन्या कृताचीनामवाहोसि नरस्वतेनो ते पदमात्रो ते विशदूषोणम् अङ्गादङ्गात् प्रत्यावैर्दोऽयं परिवर्जय अदा विशस्य तेजो वाचीनं तदेतु ते आरेयोदविषमोरौद्विषे विषमपरागभि अग्निरभिषमहे निरोधातोमो निरोणयितो दंशारमन्वोगाद्विषमहीरमृदा इन्द्रस्य उजस्तेन्द्रस्य सहस्रेन्द्रस्य बलं सेन्द्रस्य वीर्यां सेन्द्रस्य निम्नं सा जिष्णवे योगाय ब्रह्मयोगैरवोदग्नि इन्द्रस्य उजस्तेन्द्रस्य सहस्रेन्द्रस्य बलं सेन्द्रस्य वीर्यां सेन्द्रस्य निम्नं सा विजिष्णवे योगाय क्षत्रयोगैरवोदग्नि इन्द्रस्य उजस्तेन्द्रस्य सहस्रेन्द्रस्य बलं सेन्द्रस्य वीर्यां सेन्द्रस्य निम्नं सा जिष्णवे योगाय इन्द्रयोगैरवोदग्नि इन्द्रस्य उजस्तेन्द्रस्य सहस्रेन्द्रस्य बलं सेन्द्रस्य वीर्यां सेन्द्रस्य निम्नं सा जिष्णवे योगाय सोमयोगैरवोदग्नि इन्द्रस्य उजस्तेन्द्रस्य सहस्रेन्द्रस्य बलं सेन्द्रस्य वीर्यां सेन्द्रस्य निम्नं सा जिष्णवे योगाय सुयोगैरवोदग्नि इन्द्रस्य उजस्तेन्द्रस्य सहस्रेन्द्रस्य बलं सेन्द्रस्य वीर्यां सेन्द्रस्य निम्नं सा जिष्णवे योगाय विश्वानि मा भूतानि वोति सन्तु युक्तामो आपत्ता अग्नेर्भागस्था अपां शुक्रमा देवीर्वत्यो अस्मासु दत्ता प्रजापोतेर्वोदाम्नास्मै लोकायो साधये इन्द्रस्य भागस्था अपां शुक्रमा देवीर्वत्यो अस्मासु दत्ता प्रजापोतेर्वोदाम्नास्मै लोकाय साधये सोमस्य भागस्था अपां शुक्रमा देवीर्वत्यो अस्मासु दत्ता प्रजापोतेर्वोदाम्नास्मै लोकायो साधये वरुणस्य भागस्था अपां शुक्रमा देवीर्वत्यो अस्मासु दत्ता प्रजापोतेर्वोदाम्नास्मै लोकायो साधये मित्रावरुणयोर्भागस्था अपां शुक्रमा देवीर्वत्यो अस्मासु दत्ता प्रजापोतेर्वोदाम्नास्मै लोकायो साधये यमस्यो भागस्था अपां शुक्रमा देवीर्वत्यो अस्मासु दत्ता प्रजापोतेर्वोदाम्नास्मै लोकायो साधये पितॄणां भागस्था अपां शुक्रमा देवीर्वत्यो अस्मासु दत्ता प्रजापोतेर्वोदाम्नास्मै लोकायो साधये देवस्यो सवितुर्भागस्था अपां शुक्रमा देवीर्वत्यो अस्मासु दत्ता प्रजापोतेर्वोदाम्नास्मै लोकायो साधये यो वो आपो पां भागो स्वान्तर्योजिष्यो देवयजो नः इदं तमिति सृजामितं मा व्यवोनिथि तेन तमभ्यतिसृजामो योऽस्मान् वेद्यं वयन्दिग्नः सम्बोधेयं तं सृजीयानेन ब्रह्मो नानेन कर्मो नानयामेन्या
यो वापोपामूर्मिरस्वान्तर्योदिशो देवयजो नः इदं तमतिसृजामि तम्माभ्यवो नखि वो निखि तेन तमभ्यतिसृजामो योऽस्मान् वेश्यं मैन्विद्वाः तं बोधेयं तं सृहीयानेन ब्रह्मोणानेन कर्मोणानयामेन्या यो वापोपां वत्तो सान्तर्योदिशो देवयजो नः इदं तमतिसृजामि तम्माभ्यवो निखि तेन तमभ्यतिसृजामो योऽस्मान् वेश्यं मैन्विद्वाः तं बोधेयं तं सृहीयानेन ब्रह्मोणानेन कर्मोणानयामेन्या यो वापोपां वृषो भूस्वान्तर्योदिशो देवयजो नः इदं तमतिसृजामि तम्माभ्यवो निखि तेन तमभ्यतिसृजामो योऽस्मान् वेश्यं मैन्विद्वाः तं बोधेयं तं सृहीयानेन ब्रह्मोणानेन कर्मोणानयामेन्या यो वापोपामिरण्यगर्भो स्वान्तर्योदिशो देवयो नः इदं तमतिसृजामि तम्माभ्यवो निखि तेन तमभ्यतिसृजामो योऽस्मान् वेश्यं मैन्विद्वाः तं बोधेयं तं सृहीयानेन ब्रह्मोणानेन कर्मोणानयामेन्या यो वापोपामहिमा कृष्णदिव्यो स्वान्तर्योदिशो देवयजो नः इदं तमतिसृजामि तम्माभ्यवो निखि तेन तमभ्यतिसृजामो योऽस्मान् वेश्यं मैन्विद्वाः तं बोधेयं तं सृहीयानेन ब्रह्मोणानेन कर्मोणानयामेन्या ये वो आपोपामग्नयो स्वान्तर्योदिशा देवयजो नः इदं तानतिसृजामि तान्माभ्यवो निखि तैस्तमभ्यतिसृजामो योऽस्मान् वेश्यं मैन्विद्वाः तं बोधेयं तं सृहीयानेन ब्रह्मोणानेन कर्मोणानयामेन्या यदर्वाचीनं त्रय्यायणादनुतं किञ्चोदिमा आपो मातस्मात् सर्वस्मात् दुरितात् पात्वमोदा समुद्रं वप्रहिणो विश्वां योनिमपीतरा हरिष्ठात् सर्वो आयसो माचो न किञ्चनामो मतो हरिपरापो वाचो रिब्रह्मस्मतो प्रास्मरेणो दुर्गं सुप्रतीका प्रदुस्वप्नं प्रमलं वहन्तु विष्णो क्रमोऽसितवत्नः पृथिवीं संशितोऽग्नितेजाः पृथिवीमनुविक्रोमेऽहं पृथिव्यासं निर्भोजामो योऽस्मान् वेश्यं मैन्विद्वाः समाजीवितं प्राणो योहातु विष्णु क्रमोऽसितवत्नः अन्तरिक्षसंसितो वायुतेजाः अन्तरिक्षमनुविक्रोमेऽहमन्तरिक्षात् तं निर्भोजामो योऽस्मान् वेश्यं मैन्विद्वाः समाजीवितं प्राणो जातु विष्णु क्रमोऽसितवत्नाद्यौषं विदसूर्यो तेजाः दिवमनुविक्रोमेऽहं दिवसं निर्भोजामो योऽस्मान् वेश्यं मैन्विद्वाः समाजीवितं प्राणो जातु विष्णु क्रमोऽसितवत्नादिशं जितो मनस्तेजाः दिजोनुविक्रोमेऽहं दिव्यसं निर्भोजामो योऽस्मान् वेश्यं मैन्विद्वाः समाजीवितं प्राणो जातु विष्णु क्रमोऽसितवत्नाशासं जितो वातो तेजाः आशानुविक्रोमेऽहमाशाभ्यर्थं निर्भोजामो योऽस्मान् वेश्यं मैन्विद्वाः समाजीवितं प्राणो जातु विष्णु क्रमोऽसितवत्नहरितं वितस्तामो तेजाः अर्चोनुविक्रोमेऽहमृद्भ्यर्थं निर्भोजामो योऽस्मान् वेश्यं मैन्विद्वाः समाजीवितं प्राणो जातु विष्णु क्रमोऽसितवत्नः यज्ञं जितो ब्रह्मो तेजाः यज्ञमनुविक्रोमेऽहं यज्ञात् तं निर्भोजामो योऽस्मान् वेश्यं मैन्विद्वाः समाजीवितं प्राणो जातु विष्णु क्रमोऽसितवत्नः औषधी संसितस्तोमो तेजाः औषधीरनुविक्रोमेऽहं समाजीवितं प्राणो जातु विष्णु क्रमोऽसितवत्नः औषधी संसितस्तोमो तेजाः औषधीरनुविक्रोमेऽहम् औषधीभ्यर्थं निर्भोजामो योऽस्मान् वेश्यं मैन्विद्वाः समाजीवितं प्राणो जातु
विष्णु क्रमो सवत्नाभ्रं शितो वरुण तेजाः क्रमो सिजवत्नः करीरं शितो नो तेजाः कृषिमनु विकरो में हम कृष्यास्तम निर्भोजामो योस्मा द्वेष्यमेन विष्मः समाजीतं प्राणो जातु विष्णु क्रमो सिजवत्ना प्राणसंहित पुरुष तेजाः प्राणमनु विकरो में हम प्राणात्तम निर्भोजामो योस्मान् द्वेष्यमेन विष्मः समाजीतं प्राणो जातु जितमस्माकमुद्वेन्नमस्माको मध्यष्टां विश्वापृतो नाराति इदमहमामुष्यायन श्रीशामुष्या पुत्रस्य वर्चस्तेज प्राणमायुर्निवेशयामीदमेन मदराञ्चं पारयामि सूर्यस्यावृतो मन्मावर्ते दक्षिणा मन्मावृतम् सामे द्रवीणं यच्छतु सामे ब्राह्मणवर्चसम् दिशो ज्योतिष्मतीरव्यावर्ते तामे द्रविणं यच्छन्तु तामे ब्राह्मणवर्चसम् सप्तऋषीनव्यावर्ते ते मे द्रविणं यच्छन्तु ते मे ब्राह्मणवर्चसम् ब्रह्माव्यावर्ते तन्मे द्रविणं यच्छतु तन्मे ब्राह्मणवर्चसम् ब्राह्मणाम् अव्यावर्ते ते मे द्रविणं यच्छन्तु ते मे ब्राह्मणवर्चसम् यं वयं मृगयामहे तं वधै शृण्वामहि या ते परमेशिनो ब्रह्मणापि पदामतं वैश्वानरस्य दंशाभ्यां हेतिस्तं समोदाधभि इयन्तं साप्ताहुतिसमिद्देवी सह्यति ज्ञाज्ञो वरुणस्य वन्दोऽधि सोमुमामुष्यायणममुष्या पुत्रमन्ने प्राणे बोधाना यत्ते अन्नं भुवस्वदा क्रियते पृथिवी मनु तस्यो न स्वं भुवस्वते सम्प्रयच्छ प्रजापते अबोधिव्याहो चायिषं रसेन समो पुरुष्महि पयस्वानग्नागो मन्तं मा संसूज वर्चोसा सम्माग्ने वर्चोसा श्रीरं प्रजया समायुजा मृत्युर्मे अस्य देवा इन्द्रो विद्यात्वर्षिभिः यदगने अद्यमीतु नाशपातो यद्वाचस्पृष्टं जनयन्तरेवाः मन्योर्मनोदर्शरव्या जायोते यातया विद्यर्हो यातु दानानो पराश्नी तवोदा यातु दानान् पराग्नेरस्थो हरोसाश्नी परार्चिषामूरो देवांसिनी परासुत्रवशोषु च दर्शिनी अवामस्मै वज्रं प्रहोरामि चतुर्वृष्टिं विद्याय विद्वान् सो अस्याङ्गानि प्रशृणातु सर्वा तन्मे देवानुजानन्तु विश्वे अरातीयोरभ्रातृव्यसुहार्दो द्विषरशिराः अपवृष्ट्याम्योजोषा वर्ममह्योमयं मणिपाला जातको ऋषरि पूर्णो मन्थेन मागो मद्रसेन सवर्चोषा यत्वाशिक्व अपरावत् परावोधी तर्कास्तेन वास्या आपस्वातस्मात् जीवला पुनन्तु जो यशिगम् हिरण्यकसुरगयं मणिश्रद्धां यज्ञं महोदरोतो गृहे वो सकुनोतीति तस्मै घृतं सुरां मद्वन्नो मन्नं करामहे सनपि देवो पुत्रे व्यसे अशे अशितर्दूयो यश्वश्वो देवेभ्यो मणिरेत्या यमबध्नाद्हत्वमणिं बालं दर्शितो मुग्रं कोधिरमोजोषे तमग्निप्रत्यो मुञ्चतो अस्मै दुहाज्यम्बूयो यश्वश्वस्तेन त्वन्विजतो योहि यमबध्नाद्हत्वमणिं बालं दुर्दाश्रुतो मुग्रं कोधिरमोजोषे तमिन्द्र प्रत्यो मुञ्चतौ जोषे वीर्यायकं सोऽस्मै बलमिद्दुहे भूयो यश्वश्वस्तेन त्वन्विजतो योहि यमबध्नाद्हत्वमणिं बालं दुर्दाश्रुतो मुग्रं कोधिरमोजोषे तं सोम प्रत्यो मुञ्चत भये श्रोत्राय चक्षोषे सोऽस्मै वर्चयिद्दुहे भूयो यश्वश्वस्तेन त्वन्विजतो योहि यमबध्नाद्हत्वमणिं बालं दुर्दाश्रुतो मुग्रं कोधिरमोजोषे तं सूर्य प्रत्यो मुञ्चत तेने माओजयद्दिशाः
सुवस्मै भूतिमिद्दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्मणिं बालं गर्दर्शितो मुग्धं सोऽधिरमोजोषे तं विवरच्चन्द्रमा मणिमसुराणां पुरोजे दानवानां हिरण्यै सुवास्मै श्रियमिद्दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्वाताय मणिमाशवे सुवास्मै वाजिनां दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्वाताय मणिमाशवे तेने मां मणिना कृषिमश्विनामभिरक्षमास्या नापस्वातस्मात् जीवला पुनन्तु जो यशिकम् हिरण्यकसुरगायं मणिश्रद्धां यज्ञं महो दरोतो गृहे वो सतुनोतीति तस्मै घृतं सुरां मद्वन्नो मन्नं क्षदामहे सनापितेवो पुत्रे व्यशेयशे अर्षिततु भूयो यश्वश्वो देवेभ्यो मणिरेत्या यमवद्नात् बृहस्पतिर्मणिं बालं कृतश्रुतो मुग्रं क्रोधिरमोजोषे तमग्निप्रत्यो मुञ्चतो अस्मै दुहाज्यं भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्मणिं बालं कृतश्रुतो मुग्रं क्रोधिरमोजोषे तमिन्द्र प्रत्यो मुञ्चतौ जोषे वीर्यायकम् सुवास्मै बलमिद्दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्मणिं बालं घृतर्षितो मुग्रं क्रोधिरमोजोषे तं सोम प्रत्यो मुञ्चत भये श्रोत्राय चक्षोषे सुवास्मै वर्चयिद्दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्मणिं बालं घृतर्षितो मुग्रं क्रोधिरमोजोषे तं सूर्य प्रत्यो मुञ्चत तेने माओजय दिशाः सुवस्मै भूतिमिद्दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्मणिं बालं गर्दश्रुतो मुग्धं क्रोधिरमोजोषे तं विवरच्चन्द्रमा मणिमसुराणां पुरोजे दानवानां हिरण्यै सुवस्मै श्रियमिद्दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्वाताय मणिमाशवे सुवास्मै वाजिनां दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्वाताय मणिमाशवे तेने मां मणिना कृषिमश्विनामभिरक्षता रभिजगभ्यामो दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्वाताय मणिमाशवे तं बिभर सविता मन्तेने तमोजयन् स्वाहा सुवास्मै सुहृदान् दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्वाताय मणिमाशवे तमापो विभ्रोतिर्मणिं ददा दावन्त्यक्षीताः स्वाभ्यो मृतमिद्दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्वाताय मणिमाशवे तं राजा वरुणो मणिं प्रत्यो मुञ्चत शम्भुवां सुवास्मै सत्यमिद्दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्वाताय मणिमाशवे तं देवा विव्रतो मणिं सर्वान् लोकान् राजो यान्न तेभ्यो अजितिमिद्दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्वाताय मणिमाशवे तमिमं देवता मणिं प्रत्यो मुञ्चन्त शम्भुवां साभ्यो विश्वमिद्दुहे भूयो भूयश्वश्वस्तेन त्वन्विषतो जोयि अर्धवस्तमो वद्नतार्थवास्तमो वद्नता संवत्सरस्तंवद्वा सर्वं भूतं विरक्षति अन्तर्देशाओ वद्नत प्रदेशस्तमो वद्नता प्रजापोतिसृष्टो मणिर्विशतो मेधोराम् अथः अथर्वाणो वद्नता सर्वनाओ वद्नता तैरमेदिनो अंगिरसो रस्यूनां विविधो पुरस्तेन त्वन्विषतो जोयि तन्धाता प्रत्यो मुञ्चत सबूतं जो कल्पयतो तेन त्वन्विषतो जोयि यमवद्नात् बृहस्पतिर्देवेभ्यो असुरक्षितिं समायं मणिरागो मद्रसेन सवर्त्योजा यमवद्नात् बृहस्पतिर्देवेभ्यो असुरक्षितिं समायं मणिरागो मत्सहवो वीरजा विभेरन्नेन प्रजया सह यमवद्नात् बृहस्पतिर्देवेभ्यो असुरक्षितिं
समाय मणिरागो मत्सहवीयवाभ्यां मोसाभूत्यासा यमवद्नाथ हर्षदेवे दुरक्षितिं समाय मणिरागो मन्मदोर्गतस्य दारो याकीलालेन मणिस्सः यमवद्नाथ हर्षदेवे दुरक्षितिं समाय मणिरागो मधुजया पयोजासः द्रवीणेन शियासः यमवद्नाथ हर्षदेवे दुरक्षितिं समाय मणिरागो मत्तेजोधात्वियासः यशोधा कीर्त्यासा यमवद्नाथ हर्षदेवे दुरक्षितिं समाय मणिरागो मत्सर्वाभिर्भूतिभिस्सह तमिमं देवता मणिमय्यन्दरतु पुष्टोहे अभिभूं चक्रवर्धोनं सपत्नदम्भोनं मणिं ब्रह्मोणा तेजोदासः प्रतिमुञ्चामि मे शिवाम् असपत्नसपत्नः सपत्नान् मे धोराम् अगात् उत्तरोरन्विशतो मामयं मणिकृणोतु देवयाः यस्योलोकायिने त्रयपयो दुग्धं वासोते रमाय मतिरोहतु मणिप्रियैष्याय मूर्धता यन्देवा पितरो मनुष्या उपजीवन्ति सर्वदा रमाय मतिरोहतु मनुष्यैष्याय मूर्धता यथा वीर्यो मुर्वरायां कृष्टे बालेन रोहति देवामयि प्रजापशवो नो मन्नं विरोहतु यस्मै त्वायज्ञवर्धनमणे प्रत्यमूचं शिवां तन्त्वं श्रोतदक्षिणमणे श्रैत्याय जिन्मदातो एतमिदमं समाहितं दिशानो अग्ने प्रति हर्ययो मयि तस्मिन् विदेम सुमतिं स्वस्य प्रजां चतुःपशूं समिद्धे जातवेदसि ब्रह्मोणा कस्मिन्नङ्गे तवो अस्यादीति सति कस्मिन्नङ्गो ऋतमस्याद्यायीतम् त्ववरतं क्व श्रद्धास्योगो तिष्ठति कस्मिन्नङ्गे सत्यमस्य प्रतिष्ठितम् कस्मादङ्गादीप्यते अग्निरस्य कस्मादङ्गात् पवते मातरिष्वा कस्मादङ्गाद्विमीते धीचन्द्रमा मत्कम्बस्य विमानो अङ्गम् कस्मिन्नङ्गे तिष्ठति भूमिरस्य कस्मिन्नङ्गे तिष्ठत्यन्तरिक्षम् कस्मिन्नङ्गे तिष्ठत्याहिताद्यौ कस्मिन्नङ्गे तिष्ठत्युत्तोरन्दिवा वा प्रेब्धन्दीप्यत ऊर्ध्वो अगनिक्व वा प्रेब्धन् पवते मातरिष्वा यत्र प्रेब्धन्ति रवियन्त्यावर्तस्कम्बन्तं ब्रूहि कथमस्मि देवसा स्वार्धमासा क्रूयन्ति मासा संवत्सरेण सोदम्नानाः यत्र यन्त्यर्तवो यत्रार्तवार्कम्बन्तं ब्रूहि कथमस्मि देवसा वा प्रेब्धन्ति युवतीरूपे अहोरात्रे ध्रुवत संविधाने यत्र प्रेब्धन्ति रवियन्त्यापस्कम्बन्तं ब्रूहि कथमस्मि देवसा यस्मिन् सद्वा प्रजापतिर्लोकान् सर्वाम् अधारयतो कम्बन्तं ब्रूहि कथमस्मि देवसा यतपोरममो वमं यच्चो मध्यमं प्रजापोति सद्ये विश्वरूपम् योतात्कम्बप्रवीरेश तत्र यन्न प्रावीशत् यत्तद्बभूव योतात्कम्बप्रवेशभूतं कियदवविष्यन्वाशो येष एकं यदङ्गमकृणोत श्रीलाकियोतात्कम्बप्रविवेश तत्र यत्रो लोकांश्च कोशां चापो ब्रह्मणिना विदुः असत्य यत्र सत्यान्तस्कम्बन्तं ब्रूहि कथमस्मि देवसा यत्र तव पराक्रम्यो व्रतं धारयत्युत्तोरम् अर्थञ्च यत्र श्रद्धा चापो ब्रह्मो समाहिता स्कम्बन्तं ब्रूहि कथमस्मि देवसा यस्मिन् भूमिरन्तरिक्षं द्योर्यस्मिन्नध्याहिता यत्राग्निचन्द्रमा सूर्यो वासतिष्ठन्त्यार्वीता स्कम्बन्तं ब्रूहि कथमस्मि देवसा यस्य त्रयस्त्रिंशद्देवाङ्गे सर्वे समाहिताः स्कम्बन्तं ब्रूहि कथमस्मि देवसा यत्र ऋषो यप्रथमजार्जसामयजुर्महि एकर्षर्यस्मिन्नार्वीतस्कम्बन्तं ब्रूहि कथमस्मि देवसा यथामृतानि च मृत्युश्च पुरुषेरि समाहिते सोमुतो यस्यो नाड्या पुरुषेरि समाहिता स्कम्बन्तं ब्रूहि कथमस्मि देवसा यस्य च तस्रप्रयो नाड्यास्तिष्ठन्ति प्रथमाः यज्ञो यत्र पराक्रान्तस्कम्बन्तं ब्रूहि कथमस्मि देवसा ये पुरुषे ब्रह्मो विदुते विदु परमेष्ठिनम् यो वेदो परमेष्ठिनं यस्य वेद प्रजाभूतिं
जेतं ये ब्राह्मणं विदुषे स्कम्भमोऽनुसंविदुः यस्य शिरो वै वानरश्चक्षुरङ्गिरसुभो वान्न अङ्गानि यस्य यातवस्कम्बन्तं ब्रूहि कथमस्मि देवता यस्य ब्रह्ममुखो माहुर्जिह्वामोदुकशामुता विराजमूदो यस्याहुस्कम्बन्तं ब्रूहि कथमस्मि देवता यस्मादृशो अबाधक्षन्यजुर्यस्मादपाको जन्न क्षामान्यशिरोमान्यधर्माङ्गिरसो मुखां स्कम्बन्तं ब्रूहि कथमस्मि देवता रक्षाकां प्रति अग्नियश्चक्रास्यां तस्मै ज्येष्ठाय ब्रह्मणे नमः यस्य वातप्राणापानो चक्षुरङ्गिरसो भवन्न द्विजो यश्चक्रे पत्न्यानि तस्मै ज्येष्ठाय ब्रह्मणे नमः स्कम्भोदाधारप्र्यावा पृथिवी उवे मे स्कम्भोदाधारोर्वान्तरिक्षम् स्कम्भोदाधार प्रतिषडुर्वी स्कम्भ इदं विश्वम्भो नमामि वेया यश्रमातपोषो जातो लोकान् सर्वान् समानशे सोमं यश्चक्रे केवलं तस्मै ज्येष्ठाय ब्रह्मणे नमः कथं वातो निलोयति कथं नरो मते मनाः किमापसत्यं प्रेभ्यन्तीर्निलोयन्ति कदाचन महद्याक्षम्भुवो नस्य मध्ये तपोषि क्रान्तं सोरिलस्यो वृष्टे तस्मिन् जयन्ते यौकेचो देवा वृक्षस्य स्कन्धपरितो इव शाखाः यस्मै हस्ताभ्यां पादाभ्यां वाचा स्तोत्रेण चक्षुषा यस्मै देवा सदा बलिं प्रयच्छन्ति विमितेमीदं कम्बन्तं ब्रूहि कथमस्मि देवता अवतस्यो हतं तमो व्यावृतसभात्मना सर्वाणि तस्मिन् ज्योतिंस्यानि त्रीणि प्रजाभूतौ यो वेतसमीरण्ययं तिष्ठान्तं सरिले वेदा स वै गुह्य प्रजाभूतिः तन्त्रमेकेवती यूवे अभ्याक्रामं वयतषण्मो युगा प्राण्यातन्तुं स्थिरते दत्ते अन्यानापूर्ञ्जातेन गोमातो अन्ताम् तयोरम्पूर्णस्यां चोरिवन विजानामि यतरा परस्तातो पुमानेन दवयत्युद गृह्णाति पुमानेन द्विजो वाराधिनाके इमे मयूगा उभोतस्तो भुर्विभन्नामान् जगृतसोराणि वातो वे जोहूतं च भव्या च सर्वं यज्ञादितिष्ठोति स्वार्यस्योति केवलं तस्मै ज्येष्ठाय ब्रह्मणे नमः स्कम्भेने मेरितो वितेद्याौचौमिष्यते तदा स्कम्भैदं सर्वमात्मन्मध्यत्राणन्निमिषच्च यतो तिस्रोह प्रजा अतियायमायन्यान्या अर्कमभितोषन्ता बृहन् होतसौरजोषो विमानो हरितो हरिनीराविवेजा द्वादश प्रलयश्चक्रमेकं त्रीणि नव्यानि कौतज्जिकेता चत्राहोता त्रीणि शतानि शङ्कवषष्ठिश्च कीला अविचाचलाये इदं सोऽवितर्विजानीहि षड्यमाएको एकजा तस्मिन्नापित्वमिच्छन्ते येषामेको एकजा आवेशन्नीतं गुहाजरन्नामो महत्पदं तत्रेदं सर्वमार्पितो मे यत्प्राणक्रोतिसिदम् एको चक्रं वर्तते एको निमिषाक्षरं प्रभुरो निपश्चा अर्धेन विश्वम्भुवो नं च जान यदस्यार्धं वा तद्वोवा पञ्चवाही वो हत्यग्रो मे जाम्रष्टो यो युक्ता उन्सम्भो हन्ति अयातमस्य सदृशेन यातं परन्ने दियो घोरं दवीया तिर्यकपिलश्चमसौर्वबुध्नस्तस्मिन् यशो नीतं विश्वरूपम् तदा सतर्षो यशब्दसाकं ये अस्य गोपामोहतो भूः या पुरस्ताद्युज्यते याचो पश्चात् या विश्वतो युज्यते याचो सर्वदा यया यज्ञप्राङ्क्तायते तान् त्वा पृच्छामि कथमा सत्याम् ये ते ज्योतिपतोति यच्चतिष्ठोति प्राणनिमिषच्च यद्भुवोतो तद्दाधार पृथिवीं विश्वरूपं तत्सम्भूयो भवत्येको मेवा अनन्तं विदोतं पुरुत्रानन्तमन्तो वच्याश्रमन्ते तेनाकपालश्चोरति विचिन्वन् विद्वान् भूतमुत भव्योमस्य
प्रजापोतरिष्यति गर्भे अन्तर्दृश्यमानो बहुधा विहायते अर्धेन विश्वं भुवनं जजान यदस्यार्धं गौतमस्तकेतुः ऊर्ध्वम्बरान्तमुदकं कुम्भेनेवोदार्यम् पश्यन्ति सर्वे चक्षुषा न सर्वे मनोसा विदुः दूरे पूर्णेनो वसति दूर ऊनेनो हीयते महद्यक्षं भुवनस्य मध्ये तस्मै बलिं राष्ट्रभृतो वरन्ति यतः सूर्यो उदेत्यस्तं यतो च गच्छोति तदेव मन्येऽहं ज्येष्ठं तरुणात्येति किञ्चना ये अग्रवाङ् मध्योतवा पुराणं वेदं मृद्वां सोमभितो वदन्ति आदित्यमेव ते परिवदन्ति सर्वे अग्निं द्वितीयं प्रवृत्ताञ्जांसां सहस्राव्यं यो तावस्य भक्षो हरेदं तस्य पदोत स्वर्गं तथैवान् सर्वानुरास्युपराज्यो सम्पश्यन् याति भुवनानि विजा शर्केनोर्ध्वस्थो पतिब्रह्मोणार्वाङ् विपश्यति प्राणेनो तिर्यन् प्राणोति यस्मिन् ज्येष्ठमधिष्ठितम् यो वै ते विद्याधरणीयाभ्यां निर्मर्त्यते वसु स विद्वान् ज्येष्ठं मन्येत स विद्याद्रामोणं महतो अपादग्रे समो भवत्तो अग्रे स्वाराभोरतो चतुर्वाग् भूत्वा भोग्य सर्वमादत्त भोजोनां भोग्यो भवदसो अन्नो मदद्बहु यो देवमुत्तरावान्तं पासाति सनातनम् सनातनो मेन माहुरुताद्य स्यात् पुनर्नवः अहोरात्रे प्रजायेते अन्यो अन्यस्यो रूपयोः शतं सहस्रमयुतं न्यर्बुदमसङ्ख्येयं स्वमसमिन्निविष्टं तदस्यग्नन्त्यभिपश्योतैव तस्मात् देवो रोचते शेषलो बालादेको मणीयस्कमुदैकन्नेवो दृश्यते तदपरिवयीयसी देवता सा ममो प्रियात् इयं कल्याण्याजरामत्यस्यामृता गृहे यस्मै कृताशयेशयश्चकारो जजारथा तं स्त्री त्वं पुमानसि त्वं कुमारो तवा कुमारी त्वं जीर्णो दण्डेनो वञ्चसि त्वं जातो भवसि शतोऽङ्गः पुत्रैषां पितो तवा पुत्रैषामुत्रैषां ज्येष्ठौ तवा कनिष्ठः एको देवो मनसि प्रविष्ट प्रथमो जातसौ गर्भे अन्तः पूर्णात् पूर्णमुदोच्यते पूर्णं पूर्णेनोच्यते उतो तदद्य विद्यामयतस्ततपोरिषिच्यते एषा सनत्नीत्रनोमेव जातैषा पुराणी परिसर्वं बभूवा मही देव्यूषसो विभाति सैकेनैकेन मिषता विचष्टे अभिर्वै नामो देवतर्तेनास्ते परिवृता तस्या रूपेणे मे वृक्षारितारितस्या अन्ति सन्तन्न जो हात्यन्ति सन्तन्न पश्यति देवस्योपश्य काव्यन्नमो मारणजीयति अपूरवेणेषिता वाचस्ता वदन्ति यथा यतं वदन्ति यत्र गच्छन्ति तदा हुर्ब्राह्मणं महतो यत्रो देवाश्चो मनुष्याश्चारानावाविवसिताः अपान् त्वा पुष्पं पृच्छामि यत्र तन्मायाहितं येभिर्वातो ईशितप्रभाति एतदान्ते पञ्चदिशप्रतीति याहूतिमत्यमन्यन्त देवा अपान्नितारकतमेतवासन्नो इमामेषां पृथिवीं वस्त एकोऽन्तरिक्षं पर्येको बहुवा द्रिवो मेषां ददते यो विधर्ता विश्वासा प्रतिरक्षन्ते के यो विद्यात् सूत्रं वितोतं यस्मिन्नोता प्रजा इमाः सूत्रं सूत्रस्य यो विद्यात् स विद्यात् ब्राह्मणं महतो वेदाहं सूत्रं वितोतं यस्मिन्नोता प्रजा इमाः सूत्रं सूत्रस्याहं वेदाथो यद्ब्राह्मणं महतो यदन्तराद्या वा पृथिवी अग्निरैतदान्विश्वराव्याः यत्रातिष्ठन्नेको पत्नी परस्तात् त्वे वासीन् मातरिष्वा तदानीम् अप्स्वासीन् मातरिष्वा प्रविष्टा देवास्तोल्लान्यासन्नो बृहणोत सौरजोषो विमानापवो मानो हरितार्वेषा उत्तरेणेव गायत्री ममृतेधि विचक्रमे
साम्नाये सामोऽसं विदुरजस्तदृशेक्वा निवेशो न संगमो नो वसूनां देवैव सविता सत्यधर्मा इन्द्रो न तस्थौ समरेदनानाम् पुण्डरीकं नवद्वारं त्रिभिर्गुणैर्भिरावृतं तस्मिन् यक्षमात्मन्वत्तदवै ब्रह्मविदो विदु अकामो धीरो अमृतस्वयंभूरसेन तृप्तो न कुतश्च नूनाः तमेव विद्वान् विभाय मर्जोरात्मानं धीरो मजरं युवानम् अघायतामपि नैयां गान् सवत्ने युवजोमर्पयैताम् इन्द्रेण दत्ता प्रोथमाशतौ नाभ्रातृव्यग्नियजोमानस्य घातुः वेदिष्ठे चर्मो भवतु बहिर्लोमानि यानीते एषा त्वार्शनाग्रो वीर्यावा त्वयि नृत्यतु बालास्ते प्रोखोनि सन्तु जीवासम्माष्ट्वग्ने शुद्धातुं यज्ञा भूत्वा दिवं प्रेहि यतौदने यशतौदो नाम पचोति कामप्रेण सकल्पते प्रीता यस्यर्तविजः सर्वे यन्ति यथा यथन् सवर्गमारोहति यदा यत्राडस्त्री दिवं दिवा अपूपनां कृत्वा यो ददाति यतौदो नाम शतान् लोकान् समाप्नोति ये दिव्याये च वाजीवाः हिरण्यज्योतिषं कृत्वा यो ददाति यतौदो नाम ये ते देवी शमितारपक्तारो ये चोते जनाः ते त्वा सर्वे गोस्यन्ति मयिभ्यो वैशीशतौदने वसो वस्वा दक्षिण उत्तरान् मरुतस्वा आदित्या पश्चात् गोस्यन्ति साग्निस्तोममतिद्रवा देवा पितरो मनुष्या गन्धर्वाप्सरसोच्चये ते त्वा सर्वे गोस्यन्ति सातिरात्रमतिद्रवा अंतरिक्षं दिवं भूमिमादित्यान् मरुतो दिशाः लोकान् सर्वानां यो ददाति यतौदोनां घृतं प्रोक्षति सुभगा देवी देवान् गोमिष्यति भक्तारोमग्निमाहिंसीर्दिवं प्रेहि यतौदने वे देवादिविशदो अन्तरिक्षसरश्च ये चेमे भूम्यामरि तेभ्यस्तं दुःख सर्वदा क्षीरं सर्वरथो मरु यत्ते शिरो यत्ते मुखं यौ कर्णौ ये चोते हनु नामृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु यौ त ओसौ ये नासिके सिंहे च रेखी नामृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु यत्ते क्लोमाय दुर्दोऽयं पुरी तत्सकण्डिका नामृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु यते अकृत्ये मनस्य मतस्नेहसान्तं याश्चोते उदाः नामृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु यस्ते व्राशिर्यो निष्ठुर्यौ कुक्षी यच्च चर्मोते नामृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु यत्ते मज्जायदस्ति यन्मांसं यच्च लोहितम् आमृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु यौते बाहुये दोषणीयावं सौ याचोते ककुतो आमृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु यास्ते ग्रीवाये स्कन्नाया पृष्ठीयाश्च वर्षो वा आमृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु यौतो अष्टिवन्तौ ये सोष्ठीयाचोते भसतो आमृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु यत्ते पुत्रं ये ते बाला यदूधो ये चोते स्नाः आमृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु यास्ते जङ्घायाः पुष्टिकारित्यरा ये चोते शवाः आमृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु यत्ते चर्मोषधौदने यानि लोमान्यग्ने आमृक्षां दुर्दां दात्रे क्षीरं सर्वरथो मरु क्रोडौ ते सां पुरोडाशावाज्ये नाविगार्तौ तौ पक्षौ ते विकृत्वा सा भक्तारं दिवम्बा उलूखोले मुसोले यश्च चर्मोणि यो वा शूरपे तण्डुलक्कणाः जम्बावातो मातरिष्वापवो मानो भवाथाग्निस्तद्धोतातु संकृणोतु अपो देवीरमरुमतीरहृतच्युतो ब्रह्मणामस्ते प्रभृताक्षादयामि यत्कामैरमो विञ्चामि वो हन्तन्मे सर्वं सम्पद्यतां वयं श्यामपतो योरयीनां
नमस्ते यायो मानाये जाताया उतते नमः बाले वृषभेभ्यो रूपायाग्नेते नमः यो विद्या सप्त प्रवत सप्त विद्यात्मोरावता शिरो यज्ञस्य यो विद्या सवशां प्रतिगृह्णीयातो वेदाहं सप्त प्रवत सप्त वेद परावता शिरो यज्ञस्याहं वेद सोमं जास्यां विचक्षणं यया द्यौर्यया पृथिवी यया भो गुप्तायिमाः वशां सहस्रोदारां ब्रह्मोणाच्छावोदामसि शतं कंसा शतं दोग्धारः शतं गोग्धारो अधिवृष्टे अस्याः ये देवास्तस्यां प्राणन्ति देवशां विहुरे कदा यज्ञपरीरा क्षीरा सुधा प्राणामहीनुगा वशावर्जन्यो वत्नी देवाम् अप्येति ब्रह्मोणा अनुतवाग्निप्राविशदनुसोमो वशे त्वा ऊदस्ते वर्धे पर्जन्यो विद्युदस्ते स्तनावशे अभस्वं दुःखे प्रथमा उर्वरा अपोरावशे तृतीयं राष्ट्रं दुःखेन्दं क्षीरं वोषे त्वं यदादित्यैर्हूयमानो वादिष्ठरुतावरी निरसहस्रं पात्रान् पूर्वं स्वापाये अद्वशे यदनूतीन्द्रमयिनातो ऋषभो वहेतो तस्मात् ते वृत्रहापय क्षीरं क्रुद्धो हरद्वशे यत्रे क्रुद्धो धनोपतीरा क्षीरमो हरद्वशे इदं तदद्यनागश्रीवात्रेषु रक्षति त्रिषु वात्रेषु तं सोममा देव्यो हरद्वशा अथर्वा यत्रो दीक्षितो वरिष्यास्तो हिरण्ये लग्निसोमेनागोत समुदर्वेण पद्मता वशासो मुद्रमध्यष्टात् गन्धर्वै कलिविस्ता समीवासेनागोत्र समूहर्वै पदत्रिभिः वशासो मुद्रे प्राणोत्यदर्शस्सामानि विवृणोति समिसूर्येणागोत्र समुसर्वेण चक्षुषा वशासो मुद्रमत्यक्षत भदरा ज्योतिंषि विवृणोति अभिवृता हिरण्येन यदतिष्ठदावरी अशवसमुद्रो भूत्वाद्यस्कन्दद्वशे त्वा तद्भद्रा समो गच्छन्त वशादेश्यतो स्वरा अथर्वा यत्रो दीक्षितो वरिष्यास्तो हिरण्ये वशा माता राजन्यस्य वशा माता सोदित्वा वशाया यज्ञायुधं तदश्चित्रमो जायता पूर्वो बिन्दुरुदस्य रथब्रह्मो नक्ककूदारधि ततस्त्वं यज्ञे वशे ततो होता जायता आत्मस्ते गाथा भवन्नुष्ण्याद्यो बलं वशे पाजस्याज्ञे यज्ञस्तने जो रश्मयस्वा ईमाम्यामयोनं जातं दक्षिव्याञ्च वशेत्वा आन्त्रेभ्यो यज्ञे अत्रा उदरादधीरुदा यदुदरं वरुणस्यानुप्राविशतावशे तदस्वा ब्रह्मोदप्रयत्सहि नेत्रमवेत्वा सर्वे गर्वादवे पन्तजायो मानादसु स्वाहा ससु वहितामाहुर्वशेति ब्रह्मो वितृप्तसह्यसिया बन्धुः युध एकसं सृजति यो अस्या एकैद्वशि तरांसि यज्ञाहो भवन्तरोषां चक्षुर्वद्वशा वशा यज्ञं प्रत्यो गृह्णाद्वशा सूर्यो मरारयतो वशायामन्तरविशदो धनो ब्रह्मणादः वशामेवामृतो माहुर्वशां मृत्युं वासते वशे गन्धर्वो भवद्देवामोनुष्या असुरापितरऋषो या एवं विद्याच्च वशां प्रतिगृह्णीयातो तथा हि यज्ञ सर्वोपातु हेदात्रेणो पशुरान्नो तिस्रोजि वावरुणस्यान्तर्दीरत्यासनि तासां या मध्ये राजोतिषा वशादु